हरि ओम श्रूयते। हरि ओम श्रोतुं शक्यते। हरि ओम। आं महोदय श्रूयते। एवं अस्माकं अन्ये कोऽपि आगच्छन्ति, केऽपि आगच्छन्ति किम्? न जानामि। अस्तु तर्हि पाठः आरभ्यते। प्रायेण न आगच्छेत् अद्य। युष्माकं परीक्षा भवति इति सूचिता अस्ति खलु? सितम्बर मासे परीक्षा भवति इति पूर्वस्मिन् वर्गेऽपि उक्तं मया। अतः एतावत्पर्यन्तं यावत् पाठितमस्ति ते सर्वेपि विषयाः सम्यक्तया अवगन्तव्याः। अन्तिमवर्गे अहं परीक्षाविषये कथयिष्यामि। कियत् परीक्षा भवति, कति अङ्कस्य, कीदृशाः प्रश्नाः भवेयुः, एतत् सर्वं तस्मिन् वर्गे आलोच्यते। अस्तु, वर्गारम्भः भवतु। तिष्ठतु किञ्चित्, अहं सङ्गणकयन्त्रे अन्तर्जालं नास्ति, अहं दृष्ट्वा आगच्छामि किञ्चित्।
अस्तु। कर्तुं शक्यते, युगपत् कर्तुं शक्यते। अस्तु तर्हि आरभ्यते। अस्माकम् अष्टमश्लोकं यावत् जातमासीत् मन्ये। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम् एतावत्पर्यन्तम् आसीत्। इतः परमस्ति शैशवेऽभ्यस्तविद्यानां यौवने विषयिषीणां वार्धक्ये मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। इतः अद्य भवति। अस्माभिः दृष्टमासीत् चतुर्थ श्लोकात् इतः आरभ्य सोहम् आजन्म शुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितिशानाम् आनाकरथवर्त्मनाम् इत्यतः आरभ्य पंचश्लोकानाम् एकवाक्यता षण्णां श्लोकानाम् एतावत्पर्यन्तम् एकवाक्यता भवति। तत्रैव अधुना श्लोकः अस्ति शैशवेऽभ्यस्तविद्यानां यौवने विषयिषीणां वार्धक्ये मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। एतावत्पर्यन्त श्लोकेन रघुवंशीयानां नृपाणां गुणवर्णना क्रियते। महाकविना कालिदासेन अत्र षड्भिः श्लोकैः गुणवर्णना क्रियते। तत्र मध्ये अयं श्लोकः शैशवे अभ्यस्तविद्यानां ते शैशवकाले कथं सन्ति, कथम् आसन्, वार्धक्ये तेषां का दशा भवति, यौवने किं कुर्वन्ति, एतत् सर्वम् अस्मिन् अनेन श्लोकेन वर्ण्यते। तत्र किमुच्यते, ते रघुवंशीयाः कीदृशाः आसन् इति चेत् शैशवे अभ्यस्तविद्यानां ते शैशवेऽभ्यस्तविद्याः आसन्। ते नाम रघुवंशीयाः नृपाः शैशवावस्थायां बाल्यकाले कीदृशाः अभ्यस्तविद्याः अभ्यस्ता विद्यायैः ते अभ्यस्तविद्याः तेषाम् अभ्यस्तविद्यानां नाम विद्याभ्यास कृतवताम्। शैशवे ते किं कुर्वन्ति, विद्याभ्यासं कुर्वन्ति नाम ब्रह्मचर्य परिपाल्य गुरुकुले उषित्वा ते विद्याभ्यासं कुर्वन्ति स्म। अतः शैशवे अभ्यस्तविद्यानाम् इति उच्यते। इति शैशवे अभ्यस्तविद्यानाम् इतः पूर्वमपि उक्तमासीत् यथा विधि हुताग्नीनाम् इति, यथा विधिम् अनतिक्रम्य यथा विधि ते अग्नि आहुतिं कुर्वन्ति एवमेव शैशवे अभ्यस्तविद्यानां यस्मिन् समये विद्याभ्यासः उपयुक्तः तस्मिन् समये एव ते विद्याभ्यासं कुर्वन्ति स्म इति शैशवे अभ्यस्तविद्यानां। तत्र ब्राह्मणानां ब्राह्मण क्षत्रिय विषां क्रमेण नियमः अस्ति, उपनयादनन्तरं गुरुगृहे विद्याभ्यासः करणीयः। उपनयनस्य समयः भवति षड्वर्षम् अष्टमवर्षं 12 वर्षमिति मन्ये। अधिकाधिकं भवितुमर्हति 16 ब्राह्मणानां 16 वर्षं यावत् पर्यन्तं, क्षत्रियाणां 22 वर्षं यावत्, अपि च विषां वैश्यानां 24 वर्षं यावत् नाम अन्तिमसमयः अस्ति उपनयनस्य। तर्हि तादृशसमये एव सः बालकः उपनीतः सन् गुरुगृहं गत्वा विद्याभ्यासं कुर्वन्ति एवं नियमः अस्ति। अतः एव शैशवे अभ्यस्तविद्यानां बाल्यावस्थायामेव ते विद्याभ्यासं कुर्वन्ति स्म नाम यथा समये। अतः एव शैशवे अभ्यस्तविद्यानाम् इति उच्यते। पुनः यौवनकाले किं कुर्वन्ति स्म, तर्हि यौवने विषयः नाम
भोगविलासादि विषयः तम विषयम् इच्छन्ति अभिलषन्ति इति विषयैषिणः। तर्हि यौवन काले ते विषयैषिणः भवन्ति स्म। तेषां विषयैषीणां अभिलषताम्। पुनः वार्धक्ये किं कुर्वन्ति इति चेत् वार्धक्ये मुनिवृत्तीनां वार्धक्यावस्थायां वानप्रस्थ्याश्रमः तादृशाश्रमः स्वीकुर्वन्तः ते वनं गच्छन् मुनिवृत्तिम् आचरन्ति। अतः वार्धक्ये मुनिवृत्तीनाम् अपि च तादृश वानप्रस्थाश्रमे सम्यक्तया धर्मं परिपाल्य तेषां वैराग्योदयः भवति। ततश्च अन्तिमे मोक्षः इति। अतः उच्यते योगेन अन्ते तनुत्यजाम्। अन्तिम समये ते योगबलेन शरीरं त्यजन्ति। अतः किमुच्यते योगेन अन्ते योगेन तनुत्यजाम् रघूणाम् अन्वयं वक्ष्येति अग्रिम श्लोके अस्ति। तर्हि ते शैशवे अभ्यस्त विद्याः रघुवंशीयाः नृपाः शैशवकाले अस्मिन् श्लोके किम् उक्तमस्ति तर्हि चतुराश्रमः उक्तः। शैशवे अभ्यस्त विद्यानां नाम ब्रह्मचर्याश्रमः उक्तः। यौवने विषयैषीणां नाम गार्हस्थ्याश्रमः उक्तः। वार्धक्य मुनिवृत्तीनां वार्धक्य वृद्धावस्थायां मुनिवृत्ति नाम वानप्रस्थाश्रमः। योगेनान्ते तनुत्यजं नाम संन्यासाश्रमः वर्णितः। एवं मोक्षे इच्छा यदा भवति ततः यदा मोक्षोपलब्धिः भवति, मोक्षं नाम ज्ञानं यदा भवति तदा तेषां शरीरपातः साधारण जनानामिव न भवति। शरीरपातः योगेन भवति। ते योगेन एव यदा प्रारब्धकर्मणः भोगः उपजायते, भोगस्य समाप्तिः भवति, तदा ते स्वयमेव योगेन शरीरं त्यजन्ति। अतएव रामायणे भी अस्माभिः दृष्टमस्ति यथा रामेण लक्ष्मणस्य बहिष्कारः कृतः, लक्ष्मणः परित्यक्तः, तदा लक्ष्मणः योगबलेन शरीरं त्यक्तवान्, ततः स्वधाम गतवान्। सा भिन्ना कथा। परन्तु यदा मोक्षः भवति ततः परं तस्य शरीरपातः साधारण मनुष्यवत् न भवति। अतएव शरीरपातः इति उच्यते, अन्यथा मरणम् इति उच्यते। अतएव योगेन अन्ते योगेन तनु त्यजति, शरीरं त्यजन्ति। अतः ते तनुत्यजः तेषां तनुत्यजाम्। तर्हि शैशवे अभ्यस्त विद्यानां यौवने विषयैषीणां वार्धक्य मुनिवृत्तीनां योगेनान्ते तनुत्यजाम् रघूणाम् अन्वयं वक्ष्ये इति अग्रिम श्लोके उच्यते। तो अग्रिम श्लोकः अस्ति रघूणाम् अन्वयं वक्ष्ये तनुवाग् विभवोऽपि सन् तद्गुणैः करणमागत्य चापलाय प्रचोदितः। तर्हि एतावत् इतः आरभ्य सोऽहम् आजन्म शुद्धानां सह अहम् आजन्म शुद्धानाम् आफलोदयकर्मणाम् आसमुद्रक्षितिशानाम् अनाकरथवर्त्मनां यथा विधि हुताग्नीनां यथा कामार्चितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनां त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां शैशवे अभ्यस्त विद्यानां यौवने विषयैषीणां वार्धक्य मुनिवृत्तीनां अन्ते योगेन तनुत्यजां रघूणाम् अन्वयं वक्ष्ये। अत्र अन्वयः एकवाक्यता भवति। एतेषां श्लोकानाम् एकवाक्यता भवति। एतादृशानां रघूणाम् अन्वयं वक्ष्ये। रघूणां नाम रघुकुलोत्पन्नानां नृपाणां राजानाम् अन्वयः नाम वंशः। अन्वयं वंशं वक्ष्ये अहं कथयिष्यामि इत्यर्थः। कीदृशः अहं? तर्हि अहम् इत्यस्य सः अहम् इति उक्तम् आसीत्। तर्हि सः अहं नाम सः पदेन पूर्वोक्ताः विषयाः। अधुना तादृश अहं कीदृशः? तनुवाग् विभवोऽपि सन् तद्गुणैः करणमागत्य चापलाय प्रचोदितः सन् अहं रघूणाम् अन्वयं वक्ष्ये, रघूणां कुलवर्णनां करोमि इति कालिदासः प्रतिजानीते।
अवगम्यते। रघूनाम नाम रघुवंशीय नृपाणां रघुकुल उत्पन्नानां अन्वयं वंश वंशचरितं वक्ष्ये कथयिष्यामि। कीदृशः अहं तर्हि तद्गुणैः कर्णमागत्य तनुवा चापलाय प्रचोदितः तनुवाग् विभवः अपि तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः सन् अहं रघूणाम् अन्वयं वक्ष्ये। एवं भवति। अत्र पश्यतु सः अहम् इति अस्ति, तर्हि सः अहं वक्ष्ये इति उच्यते। अधुना तच्छब्दोऽपि अस्ति अस्मत् शब्दोऽपि अस्ति, तर्हि क्रियापदे प्रथमपुरुषः भवति उत उत्तमपुरुषः भवति इति चेत् मया उक्तमासीत् प्रथमपुरुष उत्तमपुरुषयोः मध्ये उत्तमपुरुषस्यैव प्राधान्यता। उत्तमपुरुष इति एतद् उक्तमासीत् वा? तर्हि अत्र अतएव वक्ष्ये इति उत्तमपुरुष एकवचने भवति, अहम् इति अस्ति यतोहि। अतएव रघूणाम् अन्वयं वक्ष्ये। तनुवाग् विभवः, तनु नाम अत्र स्वल्पः इत्यर्थः। वाग् विभवः माने नाम वाचां विभवः इति वाग् विभवः। विभवः नाम प्रसारः। स्वल्प वाचां प्रसारः विभवः इति वाग्विभवः। तनु वाग्विभवः यस्य सः तनुवाग्विभवः नाम स्वल्प वाणी प्रसारः यस्य तादृशः अहं। नाम मम वाणी, कालिदासः किं कथयति, मम वाणी प्रसारः अधिकः नास्ति, अहं स्वल्प वाणी प्रसारोऽस्मि। तादृशः अहं, तादृशोऽपि अहं तद्गुणैः नाम रघुवंशीय नृपाणां गुणैः कर्णम् आगत्य चापलाय प्रचोदितः सन् अहं रघूणाम् अन्वयं वक्ष्ये। तद्गुणैः नाम तेषां गुणैः, रघुवंशीय नृपाणां गुणैः कर्णम् आगत्य, ते गुणाः मदीय कर्णम् आगत्य किं कृतवन्तः, मां चापलाय प्रचोदितः। तैः गुणैः अहं चापलाय प्रचोदितः। चपलतायाः भावः चापला नाम चापलः नाम चापल्यं, चपलता इत्यर्थः। चाञ्चल्यं, चपलता नाम चाञ्चल्यं। तर्हि तेषां तदीय गुणाः मदीयकर्णम् आगत्य मयि चाञ्चल्यम् उत्पादितवन्तः ते गुणाः। अतः तादृशगुणैः चाञ्चल्यम् आपन्नः सन् अहं तेषां रघूणाम् अन्वयं वक्ष्ये। ते गुणाः एव मां, तैः गुणैः अहं प्रचोदितः। किं करणाय प्रचोदितः इति चेत् रघूणाम् अन्वयं वक्ष्ये इति, रघुकुलवर्णनाय प्रचोदितः। अवगतम्? एतावत् पर्यन्तं श्लोकानाम् एकवाक्यता भवति, ततः वाक्यार्थबोधः जायते। रघूणाम् अन्वयं वक्ष्ये तनुवाग् विभवोऽपि सन् तद्गुणैः कर्णमागत्य चापलाय प्रचोदितः। तर्हि अत्र एकं वाक्यं भवति, तावत् ततः आरभ्य एतावत् पर्यन्तम् एकं वाक्यं भवति। रघूणाम् अन्वयं वक्ष्ये। तर्हि एतद् वाक्यं कर्मणि कथं भवति? सः अहं चापलाय प्रचोदितः सन् रघूणाम् अन्वयं वक्ष्ये।
एतद् वाक्यमस्ति तर्हि एतद् वाक्यं पुनः कर्मणि करणीयमस्ति। कर्मणि परिवर्तनीयं, तर्हि कर्मणि किं भवति? कयाचित् उच्यताम्। तेन मया चापलय प्रचोदित सन् रघूणाम् अन्वयः वक्ष्यते। किं जातं? तेन तेन मया चापलाय चापलय प्रचोदितः सन् प्रचोदितः सन् न प्रचोदितेन एवं प्रचोदितेन स्वन् स्वन्টা তৃতীয় বিভক্তি হবে स्वतः सता एवं रघूनाम् रघूणाम् अन्वयः अन्वय अन्वयः মানে একবচন वक्ष्यते। एवं अन्वयः वक्ष्यते। एतद् भवति तेन मया चापलाय प्रचोदितेन सता रघूणाम् अन्वयः वक्ष्यते। लुट् प्रत्यय प्रयोग लुट् प्रत्ययस्य प्रयोगः अत्र भवितुमर्हति। स अहं चापलाय प्रणोदित सन् रघूणाम् अन्वयस्य एवं वचनं क्रियते। अन्वयस्य वचनं वचनं करोमि। वचनं करोमि करिष्ये। हाँ, लिटि अस्ति, भविष्यत् करिष्ये लिट् इति भवति। हाँ लिट् करिष्ये अस्यैव पुनः शत्रुप्रत्ययेन भवति, शनच् प्रत्ययेन भवति। तत्र शत्रुप्रत्ययः भवति वा? वक्ष्ये इति अस्ति, तर्हि शत्रुप्रत्ययः न भवति, शनच् प्रत्ययः भवति। तर्हि वक्ष्ये सः अहं चापलाय प्रचोदितः सन् रघूणाम् अन्वयं वक्ष्यमाणः भवामि। अस्मि वा? कर्मणि शनच् भवति तर्हि कर्मणि शनच् कथं भवति? तेन मया चापलाय प्रचोदितेन सता रघूणाम् अन्वयः वक्ष्यमाणः अस्ति, समानमेव। एतत् सर्वम् अवगम्यते किम्? अन्यथा परीक्षायां क्लेशः स्यात्। वक्ष्यमाणः अस्ति। परीक्षायां तत्र पञ्चाङ्कस्य एकः प्रश्नः भवति, अनुवादः करणीयः। पुनः पञ्चाङ्कस्य एकः भवति अनुच्छेदरचना इति कश्चित् प्रश्नः भवति। तत्र कश्चित् विषयः प्रदीयते, तस्मिन्नेव विषये लेखनीयः। तत्र शुद्धता आदौ प्रधानतया अपेक्षिता अस्ति, ततः परं वाक्यसौन्दर्यमपि। वाक्यशुद्धता नाम प्रथमसोपानम् एतत्।
ततः परं वाक्य सौन्दर्यता विशेषणानां प्रयोगः सम्यक्तया भवेत्। तेन मया चापलाय प्रचोदितेन सता रघूणाम् अन्वयः वक्ष्यमाणः अस्ति। इतः परं कः प्रत्ययः अस्ति? क्ता प्रत्ययः क्रियते चेत् अर्थः भिन्नः भवति, परन्तु क्ता प्रत्ययेनापि तद् नियमः ज्ञातव्यः। क्ता प्रत्ययान्तेन अस्य वाक्यस्य परिवर्तनं कुर्वन्तु। किं भवति क्ता प्रत्ययेन? तेन मया चापलय प्रचोदितेन सत्ता रघूणाम् अन्वयः उक्तः उक्तः भविष्यति। तवतु प्रत्ययेन? अहं चापलय प्रणोदितः सन् रघूणाम् अन्वयः उक्तवान् भविष्यामि। उक्तवान् करिष्ये। किम् उक्तवान्? भविष्यामि। भविष्य इति तत्र भिन्नः धातुः अस्ति। भूधातुः केवल अस्माभिः ज्ञायते परस्मैपदी इति अस्ति, आत्मनेपदी इत्यपि अस्ति, परन्तु भिन्नगणीयः अस्ति सः। उक्तवान् भविष्यामि। वस्तुतः अहं भविष्यामि इति इत्थं न करणीयम् एवं, यतोहि कालसमुच्चयः न भवति। यतोहि उक्तवान् इत्यत्र क्तवतु प्रत्ययः भूते भवति, भविष्यामि इत्यत्र लिट् लकारः भविष्यति अर्थे भवति, तर्हि अतीतभविष्यतोः कालयोः तत्र समन्वयः युगपत् कथं भवति? अतः उक्तवान् इति अर्थः समानः न भवति, कालस्य अत्र भिन्नता अस्ति। अत्रापि तथैव। उक्तः भविष्यति तत्रापि किञ्चित् तथा सामञ्जस्यं कर्तुं शक्यते, तथापि अन्वयः उक्तः। एवम्। अस्तु, इतः परमस्ति तं सन्तः श्रोतुम् अर्हन्ति सदसद व्यक्तिहेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिः श्यामिकापि वा। अनेन श्लोकेन किमुच्यते? एतावत्पर्यन्तं रघुवंशमहाकाव्यस्य कः विषयः, कः ग्रन्थकर्ता इति एतत् सर्वम् उक्तमस्ति। सम्प्रति अस्य ग्रन्थस्य अधिकारी कः इत्यस्मिन् विषये ग्रन्थकारः स्वयमेव निर्दिशति। तं सन्तः श्रोतुम् अर्हन्ति, नाम यत् रघूणाम् अन्वयं वक्ष्ये इति उक्तवान्, रघुकुलवर्णनमहं करिष्यामि इति उक्तवान्, तादृश रघुकुलवर्णनं श्रोतुं के अर्हन्ति, के प्रभवन्ति इति चेत् तं सन्तः श्रोतुं प्रभवन्ति। सन्तः कीदृशाः सन्तः इति चेत् सदसद व्यक्तिहेतवः सन्तः श्रोतुम् अर्हन्ति। कुतः एतत् इति चेत् हेतुभूतं वाक्यमस्ति। द्वितीयं वाक्यं हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिः श्यामिकापि वा। हेम्नः विशुद्धिः श्यामिका अग्नौ एव संलक्ष्यते। अतः
तम सन्तः एव श्रोतुम् अर्हन्ति यतोहि ते सदसद व्यक्ति हेतवः भवन्ति इति अस्य श्लोकस्य अर्थः। तम नाम तादृश महाकाव्य तम नाम रघुवंशम अन्वयः इति उक्तमासीत् अतः एव तम इति पुंलिङ्गे पुंलिङ्ग शब्दः पुंसी दर्शनम कुतः अन्वयं वक्ष्यति उक्तवान् अन्वय शब्दः पुंसी अस्ति अतः तादृशम् अन्वयं कः श्रोतुम् अर्हन्ति अतः एव तं सन्तः श्रोतुम् अर्हन्ति सन्तः सज्जनाः श्रोतुम् अर्हन्ति शक्नुवन्ति कीदृश कुतः एतत् इति चेत् सदसद् व्यक्ति हेतवः यतोहि सन्तः सज्जनाः एव सदसद् व्यक्ति हेतवः सदसतोः व्यक्ति कारणाः व्यक्ति कारणभूताः सत् नाम सत् नाम सत् नाम काव्ये सत् नाम किम गुणः असत् नाम दोषः अतः काव्ये सदसद् गुणदोषयोः विभागः व्यक्ति नाम विभागः व भेदः कैः कर्तुं शक्यते सद्भिः ये सज्जनाः सहृदयाः इत्यर्थः सहृदया एव काव्ये गुणदोषं विविनक्ति सज्जनः एव अतएव सज्जनाः सदसद् व्यक्ति हेतवः सदसद् व्यक्ति कारणभूताः सन्ति सद्भिः नाम अत्र सज्जनाः सहृदयाः इत्यर्थः यतोहि सहृदय एव काव्ये कः दोषः कस्य गुणः इति निर्णेतुं शक्नोति अतः तादृशाः सहृदयाः एव इमम् अन्वयं श्रोतुम् अर्हन्ति रघुवंशीय कुलवर्णनां श्रोतुम् अर्हन्ति इति उच्यते कुतः यतोहि अग्नौ एव हेम्नः सुवर्णस्य हेमन् इति प्रातिपदिकं तस्य षष्ठी एकवचने हेम्नः इति भवति हेम्नः नाम सुवर्णस्य विशुद्धिः विशुद्धिः नाम परिशुद्धता श्यामिका नाम दुष्टता तर्हि सुवर्णस्य परिशुद्धता अपि च दुष्टता क्व निर्णीयते क्व संलक्ष्यते इति चेत् अग्नौ अग्निरेव समर्थः सुवर्णस्य गुणदोष निर्णये अतएव अग्नौ हेम्नः विशुद्धि श्यामिका दुष्टता च संलक्ष्यते अतः एव एतत् रघुवंश महाकाव्यं सन्तः एव श्रोतुमर्हन्ति यतोहि ते एव काव्यस्य गुणदोषान् सम्यक् जानन्ति इति अनेन श्लोकेन उच्यते तं सन्तः श्रोतुमर्हन्ति सदसद् व्यक्ति हेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिश्यामिकापिव श्लोकार्थः अवगतः अत्र प्रयोगविशेषः कश्चित् नास्ति सदसद् व्यक्ति हेतवः इत्यत्र कः समासः तर्हि सच्च असच्च इति सदसति सदसतोः व्यक्तिः सदसद् व्यक्तिः सदसद् व्यक्तेः हेतवः इति सदसद् व्यक्ति हेतवः व्यक्तिः नाम विवेकः विभागः किं सत् किम् असत् इति यः सम्यक् जानाति अतएव सन्तः एव सदसद् व्यक्ति हेतवः सदसतोः विभागे कारणभूताः अतएव ते एव इमम् अन्वयं श्रोतुम् अर्हन्ति श्लोकार्थः अवगतः
श्लोकार्थः अवगतः किम्? आं महोदय। अधुना वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन् महीक्षितामाद्यः प्रणवश्छन्दसामिव। अधुना रघुवंश वर्णना आरभ्यते इतः परम्। एतावत् पर्यन्तं मंगलाचरणं, मंगलाचरणे अधिकारी विषय संबंध प्रयोजनं, प्रयोजनं किं? तर्हि रघुवंशीय राज्ञां गुणवर्णना एव ज्ञानं, तादृश काव्य ज्ञानम्, अपि च रसः प्रयोजनं, रसानन्दः, ब्रह्मानन्द सहोदर रसानन्दः प्रयोजनं काव्यस्य, तथा तदेव प्रयोजनं भवति। अपि च अन्यानि अपि प्रयोजनानि सन्ति। इति प्रयोजनानि तु प्रसिद्धानि। अधिकारी तु सज्जनाः सहृदयाः। विषयः तर्हि रघुवंशीय राज्ञां कुलवर्णना विषयः, विषयेन सह ग्रन्थस्य प्रतिपाद्य प्रतिपादक भाव संबंध। विषयः प्रतिपाद्यः, ग्रन्थः प्रतिपादकः, अतः ग्रन्थ विषययोः प्रतिपाद्य प्रतिपादक भाव संबंधः। अधिकारिणापि सम्बन्धः कैश्चित् उच्यते, तर्हि अधिकारिणा सह अस्य विषयेन सह सम्बन्धः वक्तव्यः। तर्हि विषयेन सह सम्बन्धः ग्रन्थस्य भवितुमर्हति, अधिकारिणः अपि भवितुमर्हति। ग्रन्थस्य विषयेन सह सम्बन्धः कः इति चेत् प्रतिपाद्य प्रतिपादक भाव सम्बन्धः। विषयेन सह अधिकारिणः कः सम्बन्धः इति चेत् ज्ञात्री ज्ञेय भाव सम्बन्धः। ज्ञात्री ज्ञेय भाव संबंध, विषयः ज्ञेयः, अधिकारी ज्ञाता इति ज्ञात्री ज्ञेय भाव संबंधः इति बहुत्र पृच्छ्यते। एवं सर्वत्रैव ग्रन्थेषु मंगलाचरणे एवं एतत् सर्वम् अनुबंध चतुष्टयम् एतद् उच्यते। विषयः, अधिकारी, संबंध, प्रयोजनम्। ग्रन्थादौ एतत् सर्वं वक्तव्यम्, अतः अत्र ग्रन्थकारेण मंगलाचरणे एव वक्तव्यं, परन्तु मंगलाचरणे अनुक्त्वा तत्र अग्रिमश्लोकेन उक्तमस्ति। अस्तु, एतावत् पर्यन्तं ग्रन्थस्य कः विषयः, सम्बन्धः कः, किं प्रयोजनम्, एतत् सर्वम् अधिकारी कः, एतत् सर्वम् उक्तमस्ति। अधुना प्रकृतग्रन्थः आरभ्यते। तत्र रघुवंशीय नृपाणां वर्णना सम्प्रति प्रारभ्यते। तत्र आद्यः नृपः कः आसीत् इति चेत् उच्यते वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन् महीक्षितामाद्यः प्रणवश्छन्दसामिव। वैवस्वतः नाम रघुवंशीयाः नृपाः सूर्यवंशीयाः इत्युच्यन्ते। तत्र आदौ एव चन्द्रवंशोत्पत्तिः, सूर्यवंशोत्पत्तिः इति वंशद्वयस्य उत्पत्तिः जाता। ततः परम् अन्येषां राजानां वर्णना उत्पत्तिः जाता इति उच्यते पुराणेषु। तत्र रामः, भगवान् श्रीरामचन्द्रः सूर्यवंशीयः, अतः तत्र भगवान् सूर्यदेवः एव आद्यः नृपः। तस्यैव पुत्रः आसीत् सूर्यः एव विवस्वान् इति उच्यते। विवस्वत् इति प्रातिपदिकं प्रथमैकवचने विवस्वान्। विवस्वतः गोत्रापत्यमिति वैवस्वतः इति भवति। विवस्वतः पुत्रः वा वैवस्वतः, तादृशः वैवस्वतः नाम सूर्यस्य पुत्रः वैवस्वतः कः, मनुः। वैवस्वतो मनुर्नाम माननीयो मनीषिणां, मनीषिणां सह माननीयः आसीत्। आसीत् महीक्षिताम् आद्यः, महीक्षितां नाम पृथिवीश्वराणाम् आद्यः सः राजा आसीत्। यथा सः आद्यः राजा आसीत्। कीदृशः सः माननीयः, तर्हि मनीषीणां सः माननीयः। कथं? यथा छन्दसां प्रणवः, अथवा सः महीक्षितां नाम पृथिवीश्वराणाम् आद्यः। कीदृशः आद्यः? यथा छन्दसां प्रणवः आद्यः इति उभयथापि व्याख्यानम् अत्र भवितुमर्हति।
वैवस्वतो मनुर्नाम माननीय मनीषिणां सः मनुः मनीषिणां माननीयः आसीत्। तर्हि कीदृशः माननीयः आसीत् इति चेत् छन्दसां यथा प्रणवः, प्रणवः नाम ओङ्कारः, छन्दः नाम वेदः। तर्हि वेदेषु यथा ओङ्कारः माननीयः मुख्यः तद्वत् सः सोऽपि वैवस्वतः मनुः अपि माननीयः आसीत्, सम्मान्यः आसीत् इति इत्यपि भवितुमर्हति। अथवा सः महीक्षितां नाम मही नाम पृथिवी, महीक्षिताः नाम पृथिवीश्वराः। तर्हि पृथिवीश्वराणाम् आद्यः आसीत्। कीदृशः आद्यः इति चेत् छन्दसां यथा प्रणवः आद्यः। छन्दसां कः आद्यः? प्रणवः। यतोहि वेदेषु मंत्र उच्चारणम् ओंकारपूर्वकमेव भवति। आदौ ओंकारः उच्यते, अतः प्रणवः ओंकारः आद्यः। छन्दसां वेदस्य ओंकारः आद्यः। तादृशः सः आद्यः वैवस्वतः मनुः नाम महीक्षिताम् आद्यः आसीत्। पृथिवीश्वराणां सः एव आद्य पृथिवीश्वरः इति तात्पर्यम्। वैवस्वतो मनुर्नामो माननीय मनीषिणाम् आसीन् महीक्षितामाद्यः प्रणवश्छन्दसामिव। छन्दसां प्रणवः इव सः महीक्षिताम् आद्यः आसीत्। महीक्षितं नाम पृथिवीश्वराणाम् आद्यः प्रथमः आसीत्। अत्रापि महीक्षितां छन्दसाम् इत्यत्र निर्धारणे अत्र सप्तमी अस्ति। अत्र पश्यतु मनीषिणां माननीयः, माननीयः इत्यत्र कः प्रत्ययः अस्ति इति चेत् अनियर् प्रत्ययः अस्ति। अनियर् प्रत्ययः खलु। तर्हि अनियर् प्रत्ययः कर्मणि भवति अपि च भावे भवति। कर्मणि यदा भवति तदा तृतीया भवति कर्तृवाचकात्। मनीषिणः अत्र मनीषिणाम् इति षष्ठी जाता। तर्हि मया उक्तमासीत् षष्ठी अपि भवति कर्तृवाचकात् षष्ठी अपि भवति। कृदन्त शब्द प्रयोगे कर्तृवाचकात् षष्ठी अपि भवति। यथा लोकहितं मम करणीयम् इति उच्यते। मया करणीयम् इत्यपि साधु, मम करणीयम् इत्यपि साधु। तद्वत् अत्रापि अयं प्रयोगः अस्ति। अवगतम्? अत्र कथं नियमः इति चेत् तत्र कृदन्त शब्दानां योगे कर्तरि अपि च कर्मणि उभयत्रापि षष्ठी प्राप्नोति। एतद् ध्यानेन शृण्वन्तु। कृदन्त शब्द प्रयोगे कर्तृवाचकात् अपि च कर्मवाचकात् प्रातिपदिकात् षष्ठी विभक्ति युगपत् प्राप्नोति। यदि तस्मिन् वाक्ये कर्तृवाचकं पदमपि अस्ति अपि च कर्मवाचकं पदमपि अस्ति तर्हि तत्र कर्मवाचकात् प्रातिपदिकात् एव षष्ठी विभक्तिः भवति। अवगतम्? कर्मवाचकात् प्रातिपदिकात् एव षष्ठी विभक्तिः भवति। यदि केवलं कर्तृवाचकम् अस्ति तर्हि कर्तृवाचकात् षष्ठी भवति। यथा अत्र कर्मणि माननीय इत्यत्र कर्मणि प्रत्ययः अस्ति। कर्मणि प्रत्ययः अस्ति, अतः वैवस्वान् मनुः इत्यत्र प्रथमा विभक्ति अस्ति। मनुः माननीयः। कैः माननीयः इति चेत् मनीषिभिः माननीयः इति वक्तव्यम् आसीत्, परन्तु षष्ठी जाता। मनीषिणां माननीयः। यथा लोकहितं मम करणीयं। लोकहितम् इति प्रथम एकवचनम् अस्ति। लोकहितं करणीयं। मया करणीयम् इत्यपि साधु अस्ति, मम करणीयम् इत्यपि साधु अस्ति। तद्वत् यदि कृत् प्रत्ययः धातोः कर्तरि भवति तर्हि तदा कर्ता अनुक्तः भवति। तदा कर्तरि षष्ठी अपि भवितुम् अर्हति, तृतीया अपि भवितुम् अर्हति। एवम् अत्र एवं जातमस्ति। अन्यत्र उदाहरणं किमस्ति? तत्र ग्रन्थस्थम् उदाहरणमस्ति। गवां गोषु वा न, एवं नास्ति।
आश्चर्य गवां दोह अगोपेन इति वाक्यमस्ति। गवां दोहः अगोपेन, अगोपेन गवां दुहः, अत्र दुह धातु अस्ति, ततः परम् अत्र घञ् प्रत्ययः अस्ति भावे। तर्हि भावे यदा अस्ति तदा कर्मपि अनुक्तम् अस्ति, कर्ता अपि अनुक्तः अस्ति। अतः कर्तरि तृतीया प्राप्नोति, कर्मणि अनुक्ते कर्मणि द्वितीय, अनुक्ते कर्मणि द्वितीया प्राप्नोति। तर्हि अत्र द्वितीया प्राप्नोति, अत्र तृतीया प्राप्नोति। परन्तु तत्र नियमः अस्ति यत् कृदन्त शब्द प्रयोगे कर्तरि अपि च कर्मणि उभयत्रापि षष्ठी भवति। तत्र एकं सूत्रमस्ति कर्ति कर्मणोः कृति। तर्हि अत्र उभयत्रापि षष्ठी प्राप्नोति सम्प्रति। तृतीयां प्रबाद्य द्वितीयां च प्रबाद्य षष्ठीं प्राप्नोति, षष्ठी प्राप्नोति। तदा एकं भिन्नं सूत्रमस्ति, सूत्रं त्यजतु। तत्र भिन्नः कश्चित् नियमः अस्ति, तदा तेन उच्यते यदि कर्तृवाचकं पदम् अपि च कर्मवाचकं पदम् इति उभयमपि वाक्ये विद्यते, तदा कर्मवाचकात् प्रातिपदिकात् एव षष्ठी भवति, कर्तृवाचकात् तृतीया भवति। अतएव अत्र गवां दोहः अगोपेन इति जातमस्ति। यदा तु कर्तृवाचकं कर्मवाचकम् इति उभयं न तिष्ठति, यथा जगतः अत्र तथा नास्ति। जगतः कर्ता कृष्णः इत्यत्र किमस्ति? कर्ता इत्यत्र कर्तरि अस्ति, अतः कर्ता अनुक्तः अस्ति, कर्ता उक्तः अस्ति। कर्ता इत्यत्र कर्तरि त्रिच् प्रत्ययः अस्ति, अतः कर्ता उक्तः अस्ति, अतः कर्तरि प्रथमा जाता। जगत इत्यत्र अनुक्तम् अस्ति, कर्म अस्ति, अतः अनुक्त कर्मणि षष्ठी विभक्ति भवति इत्यत्र भिन्ना कथा। यथा शब्दानाम् अनुशासनम् इत्यत्र शब्दानाम् अनुशासनम् अत्र अनुशासनम् इत्यत्र भावे अस्ति, अतः अत्र आचार्येण आचार्यस्य वा इति उभयतापि भवितुमर्हति। आचार्येण आचार्यस्य वा शब्दानाम् अनुशासनम् इत्यपि उदाहरणमस्ति तत्र। अत्र भावे प्रत्ययः अस्ति, अतः कर्तापि अनुक्तः, कर्मपि अनुक्तम् अस्ति। अतः अत्र उभयत्रापि षष्ठी, तृतीयापि भवितुमर्हति, षष्ठी अपि भवितुमर्हति। अत्र तु षष्ठी एव, कर्मणि तु षष्ठी एव भवति, परन्तु कर्तरि षष्ठी अपि भवितुमर्हति, तृतीया अपि भवितुमर्हति। तर्हि वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीत् महीक्षितामाद्यः प्रणवश्छन्दसामिव इति श्लोकः निष्पन्नः अस्ति। अतः श्लोकः अस्ति
तदन्वये शुद्धिमति प्रसूत शुद्धिमत्तरः दिलीप इति राजेन्दुर इंदुः क्षीरनिधाविव। तत्र आद्यः राजा कः आसीत् इति चेत् वैवस्वतः मनुः। तादृशस्य मनोः एव वंशे अत्र उच्यते तदन्वये तादृश मनोः अन्वये अन्वयः नाम वंशः तादृशस्य मनोः वंशे शुद्धिमती इति काचित् राजमहिषी आसीत् सा प्रसूत शुद्धिमत्तरः शुद्धिमान् ततः परं तरप्रत्यय शुद्धिमत्तरः अतिशयेन शुद्धः इत्यर्थः। शुद्धिमत्तरः दिलीप इति राजेन्दुः दिलीप इति नाम्ना राजेन्दुः इंदुः क्षीरनिधौ इव क्षीरनिधि नाम क्षीरसमुद्रम् तस्मिन् क्षीरसमुद्रे यथा चन्द्रोदयः तादृश तद्वत् तस्मिन् वंशे दिलीप नामकः राजा इंदुः इव शशाङ्कः इव प्रसूतः जातः। का प्रसूतवती इति चेत् शुद्धिमतिः। तदन्वये शुद्धिमति प्रसूत शुद्धिमत्तरः दिलीप इति राजेन्दुर इंदुः क्षीरनिधाविव क्षीरनिधौ इंदुः इव दिलीप इति राजेन्दुः शुद्धिमतिः प्रसूतः। सः दिलीपः कीदृशः आसीत् इति चेत् शुद्धिमत्तरः आसीत्। सः कस्मिन् सः प्रसूतः इति चेत् तदन्वये नाम तस्य अन्वये अन्वयः नाम वंशः तस्य वंशे कस्य इति चेत् मनोः। यः महिक्षिताम् आद्यः राजा आसीत् आद्यः ईश्वरः आसीत् तस्यैव वंशे दिलीपः नाम राजेन्दुः राजा इंदुः इव इति राजेन्दुः क्षीरनिधौ इंदुः इव सः जातः। सः कीदृशः पुनः इति चेत् शुद्धिमत्तरः। अतिशयेन शुद्धिमान् इति शुद्धिमत्तरः नाम अतीव पवित्रः निष्कलङ्कः इत्यर्थः। दिलीपः नाम दिलीप नाम्ना वा दिलीप नाम इति प्रसिद्धः राजा इंदुः इव क्षीरनिधौ इंदुः नाम श्रेष्ठः यथा चन्द्रः नक्षत्रेषु श्रेष्ठः तथा तद्वत् अयं दिलीप नामकः राजा अपि तेषु श्रेष्ठः आसीत्। क्षीरनिधौ नाम क्षीरसमुद्रे यथा चन्द्रः प्रसूतः चन्द्रः जातः तद्वत् तस्मिन् वंशे दिलीप नामकः राजा जातः इति। अत्रापि तथा कश्चित् विशेषः नास्ति। तदन्वये शुद्धिमति प्रसूत शुद्धिमत्तरः दिलीप इति राजेन्दुर इंदुः क्षीरनिधाविव। पश्यतु क्वापि क्लेशः अस्ति चेत् कथयतु। अतः परमस्ति व्यूढराष्ट्रो वृषस्कन्धः शालप्रांशुर्महाभुजः आत्मकर्मक्षमं देहं क्षात्रो धर्म इवाश्रितः।
सः दिलीपः राजेन्दुः दिलीपः राजा कीदृशः आसीत् सः तर्हि तस्यैव अधुना वर्णना क्रियते व्यूढो रस्कः वृषस्कन्धः शालप्रांशुः महाभुजः आत्मकर्मक्षमं देहं क्षात्रः धर्म इव आश्रितः इति अन्वयः। तर्हि सः कीदृशः आसीत् व्यूढो रस्कः व्यूढम् उरु व्यूढम् उरः यस्य सः व्यूढो रस्कः व्यूढं नाम विस्तृतम् उरुः उरः सः व्यूढो रस्कः। अत्र बहुब्री समासः अस्ति बहुब्री समासे व्यूढ उरस् शब्दः अस्ति तर्हि व्यूढरस् इति भवति ततः उरः प्रभृतिभ्यः कप् इति सूत्रेण तत्र कप् प्रत्ययो भवति ततश्च व्यूढरस्कः इति भवति। व्यूढरस्कः इत्यस्य कः अर्थः विशाल वक्षाः नाम उरः नाम वक्षस्थलं तर्हि विस्तृतं वक्षस्थलं विपुलं वक्षस्थलं यस्य तादृशः सः दिलीपः आसीत्। अपि च किं वृषस्कन्धः वृषस्कन्धः वृषस्य स्कन्धः इव स्कन्धो यस्य सः वृषस्कन्धः वृषः नाम बलिर्वर्धः नाम वृषः नाम बलिर्वर्धः तस्य स्कन्धः इव स्कन्धः कस्य दिलीपस्य सः वृषस्कन्धः। अत्र सप्तम्युपमान पूर्वपदस्य उत्तरपद लोपश्चेति वृषस्य स्कन्धः इति वृषस्कन्धः वृषस्कन्धः इव स्कन्धो यस्य सः वृषस्कन्धः इत्येवं विग्रहः। यथा कंठे तिष्ठति इति कंठस्थः कंठस्थः कालः यस्य सः कंठे कालः। अत्र किं भवति सप्तम्युपमान पूर्वपदस्य उत्तरपद लोपस्येति वार्तिकेन समासः भवति। बहुब्रीहि प्रकरणे सिद्धान्त कौमुद्याम् एतद् वार्तिकं विद्यते। अतएव अत्र मध्य उत्तरपदस्य लोपः भवति। वृषस्य स्कन्धः इति वृषस्कन्धः आदौ षष्ठी समासः ततः वृषस्कन्धः इव स्कन्धः यस्य एवं रीत्या वृषस्कन्धः इति शब्दस्थः यः स्कन्धः तस्य लोपो भवति सः उत्तरपद इत्युच्यते उत्तरपदम् अतः तस्य लोपो भवति ततश्च वृषस्कन्धः इति भवति। ततः परं सः कीदृशः पुनः इति चेत् शालप्रांशुः शालः वृक्षः शाल नाम शालवृक्षः इव प्रांशुः नाम उन्नतः यः सः शालप्रांशुः शालवृक्षः इव उन्नतः अतएव सः शालप्रांशुः। अपि च कीदृशः सः महाभुजः महान्तो भुजौ यस्य सः महाभुजः। आत्मकर्म क्षमं देहम् आश्रितः क्षात्रः धर्मः इव स्थितः। सः आत्मकर्म क्षमं देहं नाम आत्मकर्म नाम आत्मनः कर्म क्षत्रिय कर्म किं शस्त्राजीवः शस्त्रचालनं भूतरक्षा एतत् सर्वं तस्य कर्म भवति इति आत्मकर्म तादृश कर्म क्षमं नाम तादृश कर्म आचरितुं क्षमं समर्थं देहम् इति आत्मकर्म क्षमं देहं सः आश्रितवान् आश्रितः नाम आश्रितवान्। कीदृशः तर्हि क्षात्रः धर्मः इव नाम क्षत्रियस्य ये गुणाः ते यदि देहाकारं शरीररूपं स्वीकुर्वन्ति तर्हि तादृश शरीरधारी भवति राजा दिलीपः। अतः क्षात्रः धर्मः इव क्षात्रः ये धर्माः ते धर्माः यदि अवयवं स्वीकुर्वन्ति तर्हि अवयव समुद्भूतः भवति दिलीपः। तर्हि व्यूढरस्थः दिलीपः व्यूढरस्कः वृषस्कन्धः शालप्रांशुर्महाभुजः
अपि च आत्मकर्म क्षमं देहं सः आश्रितः सः आश्रितवान् कीदृशः किमिव इति चेत् क्षात्रः धर्मः इव। आत्मकर्म इत्यत्र आत्मकर्म क्षमम् आत्मकर्मणि क्षमम् इति आत्मकर्म क्षमम् सप्तमी समासः अत्र तत्तथोक्तम्। व्यूढरस्कः वृषस्कन्धः शालप्रांशुः शालवृक्षः एव उन्नतः प्रांशुः नाम उन्नतः शालप्रांशुः महाभुजः आत्मकर्मक्षमं देहं क्षात्रः धर्म इव आश्रितः आश्रित्य स्थितवान् इत्यर्थः इति व्यूढरश्लोक। तर्हि श्लोकार्थः अवगतः। अस्तु अस्य परिवर्तनं कुर्वन्तु। इदं वाक्यं परिवर्तयन्तु। कर्मणि এটা পরিবর্তন কর্মণীতে এটা পরিবর্তন করে দেখাও। समं देहम् आश्रितम्। কি হবে? देह शब्द पुल्लिंग প্রথম থেকে रस्केन लिंगम नपुंसकी नपुंसकलिंगम् अस्ति। देहमिति नपुंसकी एव अस्ति। श्रूयते किम्? देहमिति नपुंसके अस्ति, पुंसि न भवति।
श्रूयते महोदय? आम् उच्यताम्। वुरोरस्केन आत्मकर्म समं देहम् आश्रितम्। आश्रितम्। तम तम हाँ। एतद् वाक्यम् आदौ उच्यताम्। एतत् कर्तरि अस्ति उत कर्मणि अस्ति? अत्र तप्रत्ययः कर्तरि अस्ति उत कर्मणि? कत अत्र कर्तरि अस्ति। अतएव आश्रितः व्यूढरस्कः इति जातः। अयं कर्ता। अतः एतत् कर्तरि अस्ति। तर्हि कर्तरि अस्ति चेत् अस्यैव परिवर्तनं भवति। अत्र यथा द्वितीया अस्ति आत्मकर्मक्षमं देहम् इत्यत्र, अत्रापि द्वितीया भवति। व्यूढरस्केन आत्मकर्मक्षमं देहम् आश्रितेन भूयते इति भवति। यथा पश्यतु, अहम् अस्य परिवर्तनं कर्मणि कर्मणि भवति वा? कर्मणि न भवति। अहं छात्रः इत्यस्य वाच्यपरिवर्तनं करोतु इति दीयते चेत् किं करणीयम्? अहं छात्रः। अहं छात्रः इति वाक्यस्य वाच्यपरिवर्तनं कुर्वन्तु। अयं प्रश्नः अस्ति चिन्तितं। तर्हि वाच्यपरिवर्तनं किं भवति? अहं छात्रः, सरलः एव नियमः, कश्चिदपि नियमः नास्ति। एतद् वाक्यं कर्तरि अस्ति। मया छात्रेण मया छात्रेण अत्र एका क्रिया अस्ति खलु, सर्वत्र एव अस्ति क्रिया अस्ति। तर्हि भूयते अस्ति क्रिया अस्ति चेत् भूयते इति सरलमेव अस्ति। मया छात्रेण भूयते। परन्तु एवमेव परीक्षायां सर्वत्र तिष्ठति। एन्ट्रन्स् टेस्ट् इत्यत्र यथा भवति एवं प्रश्नः दीयते, अहं छात्रः इत्यस्य वाच्यपरिवर्तनं कुर्वन्तु। सः पश्यति अत्र क्रियापदं नास्ति, तर्हि कर्मणि किं भवति? सः चिन्तयति एव। परन्तु सरलः प्रश्नः, मया छात्रेण भूयते। अस्तु। अस्तु, इतः परमस्ति सर्वातिरिक्तसारेण सर्वतेजो सर्वतेजो विभाविना स्थितः सर्वातिरिक्तसारेण सर्वतेजो विभाविना स्थितः सर्वोन्नतेनोर्विं क्रान्त्वा मेरुरिवात्मना। सः दिलीपः, राजा दिलीपः, सः कीदृशः आसीत् इति चेत् सर्वातिरिक्तसारेण,
सर्वेभ्यः समस्तेभ्यः अतिरिक्तः विशिष्टः अधिकः सारः बलं यस्य सः सर्वातिरिक्त सारः। सर्वेभ्यः अतिरिक्तः नाम विशिष्टः अधिकः सारः बलं यस्य सः सर्वातिरिक्त सारः। अपि च सर्वतेजोभिवाविना सर्वान् अखिलान् जनान् तेजसा स्वप्रतापेन अभिभवति तिरस्करोति इति सर्वतेजोभिभावि तेन सर्वतेजोभिभाविना। यदि सर्वातिरिक्त सारेण, सर्वातिरिक्त सारः नाम सर्वेभ्यः अपि अतिरिक्तः सारः बलं यस्य सः सर्वातिरिक्त सारः মানে সবার থেকেও যার অধিক বল সে হচ্ছে সর্বাতিরিক্ত সার। আর কি সর্বান তেজসা নাম স্ব প্রতাপেন অভিভবতি, অভিভবতি অভিভাব তিরস্ক্রিয়া, অভিভবতি নাম ভূধাতুর ক্ষেত্রে, ভূধাতুর ওখানে যদি অভি উপসর্গ লাগিয়ে দেওয়া হয় তাহলে তার অর্থ হয়ে যাবে তিরস্কার। সাধারণভাবে এটা জেনে রাখা দরকার। তাহলে অভিভবতি নাম তিরস্করতি, তাহলে সর্বান তেজসা তিরস্করতি इति सर्वतेजो विभावि तेन सर्वतेजो विभाविना। সর্বা মানে যে নিজের প্রতাপের দ্বারা সকলকে যে তিরস্কার করে, তিরস্কার করে এখানে এরকম অর্থ নেই যে সবাইকে অপমান করে কাউকে সম্মান দেয় না, এরকম নয়। তিরস্কার করে মানে সে তার নিজের প্রতাপের দ্বারা সবাই, তার প্রতাপের জন্য সবাই তার বস্তুতা স্বীকার করে, সমস্ত রাজা। तेन सर्वातिरिक्त सारेण सर्वतेजो विभाविना उर्विम क्रांत्वा आत्मना मेरुः इव सर्वोन्नतेः स्थितः। सर्वेभ्यः उन्नतः इति सर्वोन्नतः तेन सर्वोन्नतेन उर्विम क्रांत्वा आत्मना मेरुः इव स्थितः। अन्वयটা কিরকম হচ্ছে? सर्वातिरिक्त सारेण सर्वतेजो विभाविना सर्वोन्नतेन मेरुः इव उर्विम क्रांत्वा स्थितः एवं भूतः सः दिलीपः। उर्विम क्रांत्वा मेरुः इव स्थितः, मेरुः यथा मेरु पर्वतः उर्विम नाम पृथिवीं आक्रम्य व्याप्य स्थितः अस्ति, तद्वत् सः राजा दिलीपः अपि उर्विम पृथिवीं व्याप्य स्थितः अस्ति। अवगतम्? कीदृशेन तेन इति चेत् सर्वातिरिक्तसारेण तेन सर्वतेजो विभाविना तेन उर्विम क्रांत्वा नाम आक्रम्य नाम व्याप्य स्थितः अस्ति। सर्वातिरिक्त सारेण सर्वतेजो विभाविना स्थितः सर्वोन्नतेन उर्विम क्रांत्वा मेरुरिवात्मना।
तर्हि सर्वातिरिक्त सारेण सर्वतेजो विभाविना सर्वोन्नतेन आत्मना मेरुः उर्विं क्रान्त्वा मेरुः इव स्थितः। अत्र आत्मा आत्मना इति अस्ति। अत्र आत्मन शब्दस्य प्रयोगः कृतः। आत्मशब्दः बहुअर्थवाची अस्ति। क्वचित् आत्मशब्दस्य शरीरमित्यपि अर्थः भवति, क्वचित् इन्द्रियमित्यपि अर्थः भवति, क्वचित् आत्मा यत् परमात्मा इत्यपि अर्थः भवति, ब्रह्म इत्यपि अर्थः भवति, एवं इन्द्रियमित्यपि भवति, मनः इत्यपि भवति। एवं आत्मशब्दः बहुअर्थवाची अस्ति। अत्र आत्मशब्दः शरीरवाची। आत्मना इत्यस्य विशेषणमस्ति सर्वोन्नतम। सर्वोन्नतेन आत्मना नाम उन्नतेन शरीरेण सह उर्वीं भूमिं पृथिवीं क्रान्त्वा व्याप्य स्थितः मेरुः इव। मेरुः यथा मेरुपर्वतः यथा सर्वोन्नतत्वात् उर्वीं पृथिवीम् आक्रम्य स्थितः अस्ति, तद्वत् सोऽपि दिलीपः उर्वीम् आक्रम्य स्थितः अस्ति। श्लोकार्थः अवगतः? एतद् वाक्यं भवति एकम्। एतदेकं वाक्यं भवति। अत्रापि परिवर्तनं सम्भवति, कुर्वन्तु। सर्वातिरिक्त सारेण सर्वोन्नतेन आत्मना उर्वीं क्रान्त्वा स्थितः। एतत् तप्रत्यय तपतु प्रत्ययान्ततया कुर्वन्तु आदौ। इदमपि वाक्यं कर्तरि अस्ति। सर्वातिरिक्त सारेण इत्यत्र सर्वत्रापि करणे तृतीया विभक्ति अस्ति इति आदौ ध्येयमस्ति एतत्। अत्रापि सः दिलीपः इति पूर्ववाक्यात् दिलीप इति राजेन्दुः इति दिलीपः इति अध्याहारात् आगच्छति। दिलीपः स्थितः। कथं केन स्थितः इति चेत् आत्मना शरीरेण स्थितः। अत्र करणे तृतीया अस्ति। कीदृशेन शरीरेण? तर्हि सर्वोन्नतेन शरीरेण स्थितः। पुनः कीदृशेन? तर्हि सर्वातिरिक्त सारेण सर्वतेजो विभाविना सः दिलीपः स्थितः। करणे अस्ति। अत्र हेतौ करणे वा। कर्तरि वाक्यमस्ति चेत् तबतु प्रत्ययान्ततया करणीयं चेत् এই তো ওয়ান দিলেই তো হয়ে যাচ্ছে। क्रान्त्वा स्थितवान्। এই তো तथा किमपि नास्ति। अपरः श्लोकः अस्ति। अस्तु, अद्य एतावत्पर्यन्तं तिष्ठतु। अहमेकं वाक्यं ददामि। कर्मणि करणीयम्। एवं
एतत् कुर्वन्तु। वाक्यद्वयमस्ति, अस्य कर्मणि किं भवति, अस्यापि कर्मणि किं भवति इति उच्यताम्। दिलीपेन ग्रामं गच्छता काशीं गन्तुम् इच्छति। इष् धातुर कर्मवाच्य। दिलीपेन ग्रामं गच्छता। गन्तुम् काशीं गन्तुम् कर्मणि वाच्य ऐष्यते। इच्छति इष्यते, इष्यते, इष्यते। इष् धातु अस्ति, एवम् इष्यते। दिलीपेन ग्रामं गच्छता काशीं गन्तुम् इष्यते। अत्र एवम् अत्र न भवति। अस्तु, भवतु एतत् कुर्वन्तु, ततः परं कथयामि। अस्तु, एतत् त्यजतु, अत्रैव एतत् कथयामि। अत्र एतादृशस्थले नाम यत्र एकस्मिन्नेव वाक्ये क्रियाद्वयमपि अस्ति, कर्मद्वयमपि अस्ति। अत्र वस्तुतः कर्मद्वयमस्ति। तदा या प्रधानीभूत या क्रिया अस्ति तदनुसारी एव कर्म भवति। अस्तु, अत्र यदि सः प्रधानीभूता क्रिया अकर्मक क्रिया अस्ति तर्हि तदा अयं नियमः भवति। अवगतम्? अस्मिन् स्थले काशी एव इति भवति, काशी गन्तुम् इष्यते। नाम यस्मिन् वाक्ये क्रियाद्वयम् अपि च कर्मद्वयं तिष्ठति, तत्र उभयोः द्वयोः क्रिययोः मध्ये एका क्रिया प्रधानीभूता तिष्ठति। अवगतम्? सा प्रधानीभूता क्रिया यदि अकर्मक क्रिया अस्ति तदा तस्मिन् वाक्ये प्रधानीभूत क्रियामेव आश्रित्य
उक्तानुक्त व्यवस्था प्रचलति। अस्तु यथा पश्यतु अत्र अस्मिन् वाक्ये अत्र कर्मद्वयमस्ति क्रियाद्वयमस्ति। गन्तुमिति क्रिया अस्ति, एतत् एतत् अत्र अस्य किमपि कार्यं नास्ति, अस्य किमपि कार्यं नास्ति। अत्रैव पश्यतु यत्र क्रियाद्वयमस्ति केवलं कर्मद्वयमिति न इत्यस्य आवश्यकता नास्ति। यत्र क्रियाद्वयमस्ति तत्र प्रधानीभूता क्रिया अस्ति, सा क्रिया यदि अकर्मक क्रिया भवति तर्हि उक्तानुक्त व्यवस्था तम अनुसरति। यथा अत्र गन्तुमिति एका क्रिया अस्ति, गम धातुः गमन क्रिया अस्ति, इच्छति इत्यत्र इच्छारूपा काचित् क्रिया अस्ति। इच्छा इति क्रिया अकर्मक क्रिया अस्ति, अतः अस्मिन् वाक्ये एतदनुसारी एव उक्तानुक्त व्यवस्था भवति। अवगतम्? अतएव अत्र काशी गन्तुमिष्यते एवं भवति। यद्यपि काशी इति गम धातोः एव कर्म अस्ति काशी, परन्तु तथापि यतोहि अकर्मक धातुः अस्ति तस्मात् अत्र उक्तानुक्त व्यवस्था तमेव अनुसरति, प्रधानानुरोधिनी भवति, प्रधानानुरोधिनी भवति। अतएव दिलीपेन काशी गन्तुमिष्यते। एवमेव शक्यते इत्यत्रापि शक्नोति इत्यत्रापि तथा भवति। अतएव मया द्वितीयं वाक्यं प्रदत्तम् आसीत्। अवगतम्? परन्तु अन्यत्र न भवति। यथा अहं गृहं गत्वा ओदनं खादामि। ओदनमिति कर्तृवाचकमस्ति, नाम पुंसी अस्ति, अतः एव ओदनमिति दीयते। अन्यथा अन्नमिति दीयते चेत् बोधः नास्ति। ओदनं खादामि। अत्र पश्यतु क्रियाद्वयमस्ति कर्मद्वयमस्ति। अधुना अत्र कर्मणि किं भवति? तर्हि मया गृहं गत्वा ओदनः खाद्यते इत्येव भवति। अत्र पश्यतु अत्र प्रधानक्रिया अस्ति खादन क्रिया, तर्हि तां न अनुसरति। अत्र गृहमिति तां क्रियां न अनुसरति। कुतः? यतोहि खाद् धातुः सकर्मकः अस्ति। अत्र पश्यतु गृहम् इत्यत्र द्वितीय उभयत्र द्वितीय अस्ति, ओदन इत्यत्र परिवर्तनं भवति, अतः तत् खादन क्रिया अनुसारी भवति। परन्तु गृहम् इति गृहकर्म गम धातु अनुसारी अस्ति, अतः अत्र परिवर्तनं न भवति। अतएव नियमः नाम वैयाकरणे तथा नियमः क्रियते किम्? यदि अकर्मक धातुः अस्ति तर्हि तत्र कर्मणि नाम यदि क्रियापदद्वयमस्ति प्रधाने तरयोर् यत्र क्रिययोः पृथक् पृथक् एवं काचित् कारिका अस्ति, वाक्यपदी अस्ति एतत्, तर्हि यत्र प्रधान इतरे क्रिये स्तः प्रधान क्रिया अपि च अप्रधान क्रिया यत्र इति उभयेपि स्तः, तत्र प्रधानानुसारिणी भवति यदि अकर्मक धातुः अस्ति। अतएव अत्र अकर्मक धातुः अस्ति, अतः एव अत्र एवं परिवर्तनं भवति। काशी गन्तुमिष्यते, शक्यते इत्यत्र इष्यते शक्यते इत्यत्र एव प्राधान्येन अयं प्रयोगः दृश्यते, अन्यत्र प्राप्तुं न शक्यते। अवगतं? तर्हि वाक्यरचना काले एतत् स्मरणीयम् अस्ति। एवं वाक्यपरिवर्तने एवं तर्हि अस्माकं तत्र यदा परीक्षा भवति तर्हि पञ्चाङ्कस्य अनुच्छेदरचना, अनुवादः पञ्चाङ्कस्य, एवं वाक्यपरिवर्तनं यावत् मया कृतं कारितम् अस्ति, क्षत्रिप्रत्ययः, शानच् प्रत्ययः, क्ता प्रत्ययः, क्तवतु प्रत्ययः, अनियर् प्रत्ययः, तव्यत् प्रत्ययः, एतत् सर्वं तेन सह द्विकर्मक संख्या, सति सप्तमी एतत् सर्वमपि तिष्ठति। अपि च
क्वचित् विशेषप्रयोगः आगतः इति गद्यांशः यावत् पाठितः ततः तेषु सर्वेषु अपि प्रश्नः तिष्ठति। अतः अधुना इतः आरभ्य एव यावत् पाठितमस्ति तत् पुनः एकवारं पश्यन्तु। अवगतम्? अद्य के सन्ति तिष्ठन्तु किञ्चित्, ततः परम् अस्तु, गन्तुमर्हन्ति अत्र एतावत्पर्यन्तमेव। ओके। अस्तु, स्थाप्यते तर्हि।